नमस्काराः बन्धवः सिद्धान्तकौमुद्याः वादिप्रकरणे अद्य षडधिकद्विशततमे पाठे भवतां सर्वेषां स्वागतमस्ति। विगते पाठे गम्लृ स्लिप्लृ गतौ अनयोः लृदितोः धात्वोः सर्वेषु लकारेषु रूपाणि स्थाने स्थाने साधयित्वा निगदितानि। ततः अग्रे अद्य यम उपरमे इत्यारभ्य केषाञ्चित् धातूनां रूपाणि यथाशक्यं निगद्यन्ते। यम धातुः वर्तते उपरमे अर्थे। उपरमः उपरामः विरामः विरमणं विरमणे अर्थे विरतो भवति इत्यस्मिन् अर्थे। यम धातोः अपि मकारस्य छकारादेशो भविष्यति शिति प्रत्यये शपि परतः यथा गम धातोः तथैव यम धातुः। सूत्रे इषु गमि यमां छः इत्यत्र गमि इत्यस्य अनन्तरं यम धातोः पाठः वर्तते। यथा गम धातोः गच्छति इत्यादीनि रूपाणि तथैव यम धातोः यच्छति इत्यादि रूपाणि भवन्ति। साधनस्य आवश्यकता नास्ति। मकारस्य छकारे छेच इति तुगि तकारस्य च्युत्वेन चकारे लटि रूपाणि भवन्ति। यच्छति यच्छतः यच्छन्ति यच्छसि यच्छथः यच्छथः यच्छामि यच्छावः यच्छामः। एवमेव अन्येष्वपि सार्वधातुकलकारेषु यत्र छकारादेशो भवति लोटि यच्छतु यच्छतात् यच्छतां यच्छन्तु यच्छ यच्छतात् यच्छतं यच्छत यच्छानि यच्छाव यच्छाम। लङि अयच्छत् अयच्छताम् अयच्छन् अयच्छः अयच्छतम् अयच्छत अयच्छम् अयच्छाव अयच्छाम। विधिलिङि यच्छेत् यच्छेतां यच्छेयुः यच्छेः यच्छेतं यच्छेत यच्छेयं यच्छेव यच्छेम। लीटि यम धातुर् लीटि लिटः स्थाने प्रथम पुरुषैक वचने तिवादेशे तिपः स्थाने नलादेशे यम अ धातुर्द्वित्वे यम यम अ पूर्वस्य अभ्यास संज्ञायां हलादिशेषे यम अ नलि परे धातोः उपधायाः अकारस्य अतः उपधाया इति वृद्धिः ययाम इति रूपम्। कित्सु प्रत्ययेषु द्विवचने बहुवचने च किं भवति? अतुसादीनां कित्वात् किं भवति? एत्वाभ्यास लोपौ भवतः। अतः एक हल मध्ये नादेशादेर लिटि। किंच थलि अपि इडागम पक्षे एत्वाभ्यास लोपौ भवतः। इडागमा भावे न भवतः। इडागमस्तु थलि विकल्पेन भविष्यति भारद्वाज नियमेन वमयोः नित्यं भविष्यति क्रादि नियमेन। अन्येषु लकारेषु तास्य प्रत्ययादीनां इडागमो नास्ति धातोः अनुदात्तत्वात्। अनुदात् धातुषु मान्तेषु चत्वारः धातवः सन्ति। गम यम गम नम यमो रमिः। तत्र यम धातुः अपि वर्तते। गम धातुः गतः नम धातुः अपि गतः रम धातुः अपि गतः यम धातुः अयमस्ति। मान्तेषु ये चत्वारः धातवः सन्ति से चत्वारः अपि आगताः। तर्हि लिटि लकारे प्रथम पुरुषैक वचने ययाम इति रूपं द्विवचने एत्वाभ्यास लोपयोः जातयोः ये मतुः इति रूपं बहुवचने ये मुः इति रूपं
मध्यम पुरुषैक वचने थलि भारद्वाज नियमेन विकल्पेन इडागमे इडागम पक्षे एत्वाभ्यास लोपयोः जातयोः ये मिथ इति रूपम इडागमा भावे य यम थ मकारस्य अनुस्वारे अनुस्वारस्य परसवर्णे नकारे ययन्थ इति रूपम तौ एतौ रूपौ लिखितौ वर्तेते ग्रंथे लटि यच्छति लिटि मध्यम पुरुषैक वचने ये मिथा इडागम पक्षे ययन्थ इडागमा भावे तर्हि अन्यानि सर्वाण्यपि रूपाणि वक्तव्यानि लिटि लकारे ययाम ये मतु ये मुः ये मिथ ययन्थ ये मथुः ये म ययाम ययम ये मिव ये मिम लुटि धातोः अनिट्त्वात् इडागम निषेधे यम ता मकारस्य अनुस्वारे परसवर्णे नकारे यन्ता यन्तारौ यन्तारः यन्तासि यन्तास्थः यन्तास्थ यन्तास्मि यन्तास्वः यन्तास्मः यन्ता इति रूपं लिखितम् एवमेव लृटि लृटि लकारे स्य प्रत्यये परे मकारस्य अनुस्वारो भविष्यति अत्र परसवर्णो नास्ति परसवर्णो भवति ययि परे सकारः यय नास्ति अतः रूपाणि भवन्ति यंस्यति यंस्यतः यंस्यन्ति यंस्यसि यंस्यथः यंस्यथ यंस्यामि यंस्यावः यंस्यामः लोटि लङि विधिलिङि च रूपाणि पूर्वमेव उक्तानि अग्रे आशीर्लिङि यम्यात् यम्यास्तां यम्यासुः यम्याः यम्यास्तं यम्यास्त यम्यासं यम्यास्व यम्यास्म लुङि सिचः इडागम निषेधे एकाच उपदेशेनुदात्तात् इति सूत्रेण ततः धातोः सगागमः सिचश्च इडागमो भवति यम रम नमातां सक्च अत्र सूत्रे प्रथमः एव धातुः पठितः यम धातुः यथा रम धातोः यथा नम धातोः तथैव यम धातोः अपि सगागमो भवति सिचश्च इडागमो भवति तेन यम धातुः लुङि लकारे अडागमे प्रथम पुरुषैक वचने तिवादेशे चलौ चले स्थाने सिचि अयम स ति ते इकार लोपे अयम स त इत्यत्र सिचः इडागमे प्राप्ते एकाच उपदेशेनुदात्तात् इति निषेधे तदनन्तरं यम रम नमातां सक्च इति सूत्रेण धातोः सगागमः कित्वात् अन्तावयवो भवति यम स सिचः इडागमः टित्वात् आदिरवयवो भवति तर्हि किं रूपं जातम् अ नम स इ स तकारस्य अप्रिक्तस्य ईडागमो भवति अनम स इ स ईत इट ईट इति सलोपो भवति तदनन्तरम् इटः इकारस्य ईटश्च ईकारस्य द्वयोः स्थाने सवर्णदीर्घ एकादेशो भवति अनंस् ईत सम्मेलने अनंसीत मकारस्य अनुस्वारो भवति यम धातोः यथा नम धातोः अनंसीत तथा यम धातोः अयंसीत इति रूपम् अयंसीत अयंशिष्टाम् अयंशिशुः अयंसीः अयंशिष्टम् अयंशिष्टा अयंशिषम् अयंशिष्वा अयंशिष्मा एवं लृङि लकारे यथा लृटि तथा लृङि स्य प्रत्ययस्य इडागम निषेधे मकारस्य अनुस्वारे अयंस्यत् अयंस्यताम् अयंस्यन् अयंस्यः अयंस्यतम् अयंस्यत अयंस्यम् अयंस्याव अयंस्याम ग्रंथे लुङि लकारे रूपद्वयं लिखितम् अयंसीत् अयंशिष्टाम्
एवं अन्यानि रूपाणि स्वयं ऊहनीयानि। एवं प्रकारेण यमधातोः सर्वाणि रूपाणि निगदितानि। ततः अग्रे तपसन्तापे इति धातोः रूपाणि उच्यन्ते। धातुः संतापे अर्थे वर्तते संतापः, संतपनं, संतापनं च। यथा अभिज्ञानशाकुन्तले पद्यमस्ति, तपति तनुगात्रिमदनस्त्वा मनिषं मां पुनर्दहत्येव ग्लपयति यथा शशाङ्कं न तथा हि कुमुद्वतीं दिवसः। अतः तपति इत्यस्य अर्थः अस्ति तापयति। लटि लकारे लटि तिपि शपि सम्मेलने तपति तपतः तपन्ति तपसि तपथः तपथ तपामि तपावः तपामः। एवं सार्वधातुकेषु अन्येषु लकारेषु लोटि तपतु तपतात् तपतां तपन्तु तप तपतात् तपतं तपत तपानि तपाव तपाम। लङि अतपत अतपताम् अतपन् अतपः अतपतम् अतपत अतपम् अतपाव अतपाम। विधिलिङि तपेत् तपेतां तपेयुः तपेः तपेतं तपेत तपेयं तपेव तपेम। आर्धातुक लकारेषु लिटि तप धातोः लिटि तिपि णलि धातोर्द्वित्वे अभ्यास कार्ये त तप अ णलि परे उपधायाः अकारस्य वृद्धिः तताप। द्विवचनेषु बहुवचनेषु च त्रिषु पुरुषेषु असंयोगाल् लिट् कित् इत्यनेन प्रत्ययानां कित्वात् तेषु प्रत्ययेषु परतः अतः एक हल मध्ये नादेशादिर् लिटि इति सूत्रेण सेटि थलि च परे थलि च सेटि इति सूत्रेण एत्वाभ्यास लोपौ भवतः। तेन रूपाणि भवन्ति तताप तेपतुः तेपुः। मध्यम पुरुषैक वचने थलि इडागमे प्राप्ते एकाच उपदेशेनुदात्तात् इति निषेधे पुनः क्रादि नियमेन नित्यम इडागमे प्राप्ते तम बाधित्वा अकारवत्वात् धातोः उपदेशेत्वतः इति सूत्रेण इण निषेधः प्राप्तः। तमपि बाधित्वा ऋडितो भारद्वाजस्य इति भारद्वाज नियमेन थलि इड विकल्पो भवति। इडागम पक्षे एत्वाभ्यास लोपे रूपं भवति तेपिथ। इडागमा भावे एत्वाभ्यास लोपौ न भवतः। थलि च सेटि इति उक्तं। सेटि थलि परे एव एत्वाभ्यास लोपौ स्तः। इडागमा भावे एत्वाभ्यास लोपयोरपि अभावे त तप थ सम्मेलने ततप्थ इति रूपम्। तेपिथ ततप्थ तेपथुः तेप तताप ततप तेपिव तेपिम। लुटि धातोः अनिट्कत्वात् तप्ता तप्तारौ तप्तारः तप्तासि तप्तास्थः तप्तास्थ तप्तास्मि तप्तास्वः तप्तास्मः। लिटि तप्स्यति तप्स्यतः तप्स्यन्ति तप्स्यसि तप्स्यथः तप्स्यथ तप्स्यामि तप्स्यावः तप्स्यामः। आशीर्लिङि तप्यात् तप्यास्तां तप्यासु तप्याः तप्यास्तं तप्यास्त तप्यासं तप्यास्व तप्यास्म। लुङि हलन्तलक्षणायां वृद्धौ तप इति अकारस्य आकारो वृद्धिर्भवति। रूपाणि भवन्ति अताप्सीत् अताप्ताम् अताप्सुः अताप्सीः अताप्तम् अताप्त अताप्सम् अताप्स्व अताप्स्म। तामि तमि ते येषु प्रत्ययेषु झलोझलि इति सिचः सकार लोपो भवति। लृङि अतप्स्यत् अतप्स्यताम् अतप्स्यन्
अतप्स्यः अतप्स्यतम अतप्स्यत अतप्स्यम अतप्स्याव अतप्स्याम। एवं प्रकारेण तप धातोः अपि रूपाणि सर्वाणि उक्तानि। अत्र ग्रन्थे रूपद्वयं लिखितं। तप्ता इति लुटि लकारे धातोः अनिट्कत्वं दर्शयितुम्, अताप्सीत् इति लुङि लकारे हलन्त लक्षणां वृद्धिं प्रदर्शयितुम्। षत्वार्थं सूत्रमस्ति निशस्तपता वना सेवने। अत्र सूत्रे त्रीणि पदानि सन्ति। निशः, तपतौ, अनासेवने। निशः इत्यत्र षष्ठ्येकवचनं। तपतौ इति तपति शब्दस्य सप्तम्येकवचनं। अनासेवने सप्तम्येकवचनं। सूत्रस्य अर्थः कः? शः स्यात्। अपदान्तस्य मूर्धन्यः इत्यधिकारात् मूर्धन्यः अनुवृत्तं भवति। मूर्धन्यं भवति दन्त्यस्य सकारस्य स्थाने मूर्धन्यः शकारः। कस्य शः भवति? निशः। निशः उपसर्गस्य यः अवयवः सकारः, तस्य सकारस्य शः मूर्धन्यादेशो भवति। कदा भवति? तपतौ परे, तप धातौ परे। किंच अनासेवने अर्थे। इदम अनासेवनं किम? अनासेवनम अर्थम विवृणोति आचार्यः। न आसेवनम अनासेवनम। प्रथमं आसेवनम इत्यस्य अर्थः वक्तव्यः। स उच्यते आसेवनम अर्थात पौनः पुण्यम। क्रियायाः पुनः पुनः आवृत्तिः आवर्तनं भवति आसेवनम। ततः अन्यस्मिन् विषये आसेवन भिन्ने विषये क्रियायाः पुनः पुनः आवृत्तिः यत्र न भवति तस्मिन् विषये भवति अयं मूर्धन्यादेश विधिः। उदाहरणं निष्टपति। तपति इत्यत्र निस् इत्युपसर्ग योगे निस् तपति। अत्र निसः सकारः वर्तते, तस्मात् परः तप धातुः अस्ति। तस्मिन् तप धातौ परतः अनासेवने अर्थे निसः सकारस्य मूर्धन्यादेशो भवति। दन्त्यस्य सकारस्य मूर्धन्यादेशे कृते मूर्धन्य शकार योगे तकारस्य ष्टुत्वेन टकारो भवति। तर्हि रूपं भवति निष्टपति। निष्टपति, निष्टपतः, निष्टपन्ति, निष्टपसि, निष्टपथः, निष्टपथा, निष्टपामि, निष्टपावः, निष्टपामः। एवमेव सर्वेषु लकारेषु निस् इत्युपसर्ग योगे रूपाणि भवन्ति। अग्रे धातुरस्ति त्यज हानौ। हानौ अर्थे, त्यागे अर्थे, उत्सर्गे अर्थे, दाने अर्थे त्यज धातुः प्रयुज्यते। अत्रापि लटिति पिशपि त्यजति, त्यजतः, त्यजन्ति, त्यजसि, त्यजथः, त्यजथ, त्यजामि, त्यजावः, त्यजामः इति रूपाणि भवन्ति। सार्वधातुक लकारेषु एव रूपाणि पूर्वं वक्तव्यानि। रूपाणां साम्यात् लोटि तपतु, त्यजतु, त्यजतात्, त्यजतां, त्यजन्तु, त्यज, त्यजतात्, त्यजतं, त्यजत, त्यजानि, त्यजाव, त्यजाम। लङि अत्यजत्, अत्यजताम्, अत्यजन्, अत्यजः, अत्यजतम्, अत्यजत, अत्यजम्, अत्यजाव, अत्यजाम। विधिलिंगी त्यजेत्, त्यजेताम्, त्यजेयुः, त्यजेः, त्यजेतं, त्यजेत, त्यजेयं, त्यजेव, त्यजेम। सूक्तिरस्ति त्यजेदेकं कुलस्यार्थे। त्यजेदेकं कुलस्यार्थे। ग्रामस्यार्थे कुलं त्यजेत्। ग्रामं जनपदस्यार्थे। आत्मार्थे पृथिवीं त्यजेत्। अत्र त्यजेत् इति
पदम आवृत्तम अस्ति। प्रथमे चरणे अपि किंच अन्यत्र कुत्र त्यजेत इति पदम प्रथमे चरणे आगतम, प्रथम वारं त्यजेत एकम, पुनः द्वितीये चरणे ग्रामस्यार्थे कुलं त्यजेत, पुनः चतुर्थे चरणे आत्मार्थे पृथिवीं त्यजेत। त्यज धातु प्रयोगस्तु बाहुल्येन यत्र तत्र सर्वत्र वर्तते। त्यक्त्वा सुदुस्त्यज सुरेप्सित राज्य लक्ष्मी स्मर्यते भागवतीयं पद्यं। किम त्यक्त्वा सुदुस्त्यज सुरेप्सित राज्य लक्ष्मीम, अग्रे धर्मिष्ठ आर्य वचसा यदगादरण्यम, तत्र त्यज धातुः प्रयोगः त्यक्त्वा, त्वा प्रत्ययान्तः प्रयोगः, सुदुस्त्यजः अयमपि प्रयोगः त्यज धातुः वर्तते। त्यज धातुः प्रयोगाः बाहुल्येन प्राचुर्येण लभ्यन्ते सर्वत्र। सार्वधातुक लकारेषु रूपाणि उक्तानि, इदानीम् आर्धातुक लकारेषु रूपाणि वक्तव्यानि। लिटि त्यज धातोः लिटि तिपिण् अलि धातोर्द्वित्वे अभ्यास कार्ये तत्यज अ नलि उपधावृद्धौ तत्याज। अतुषादिषु एत्वाभ्यास लोपौ न भवतः, कुतो न भवतः? अकारस्य असंयुक्त हल मध्यस्थत्वाभावात् संयोगः वर्तते त्य तकार यकारयोः। अतः रूपाणि भवन्ति तत्याज तत्यजतु तत्यजुः। मध्यम पुरुषैक वचने अयमपि धातुः अनिट् वर्तते त्यज धातुः। जानतेषु त्यज प्रथमा एव धातुः अनिट् अस्ति। प्रच्छ त्यज निजिर्भजः भंज भुज भ्रष्ट मश्च यज युज रुज रंज विजिर स्वंज संजी सृजः। त्यज धातुः अनिट् वर्तते। धातुः अनिट्कत्वात् प्राप्तस्य इडागमस्य एकाच उपदेशेन उदात्तात् इति निषेधे क्रादिनियमेन नित्यम् इडागमे प्राप्ते अकारवत्वात् उपदेशे त्वतः इति निषेधे पुनः भारद्वाज नियमेन विकल्पेन इडागमो भवति। इडागम पक्षे तत्यजिथ इति रूपम्, इडागमा भावे तत्यज अग्रे वर्तते थ, तत्यज थ। तत्र किं भविष्यति? तत्यज थ, अत्र किं भविष्यति वदन्तु? किञ्चित् भवद्भिरपि वक्तव्यं। तत्यज थ वर्तते जकारस्य कुहोश्चु इति कुत्वं, गकारः गकारस्य खर्च इति चर्त्वं ककारः। तर्हि किं रूपं भवति? तत्यक्त। रूपद्वयं लिखितम् अस्ति। तत्यजिथ इडागम पक्षे, तत्यक्त इडागमा भावे। अग्रे तत्यजथुः तत्यज, तत्याज तत्यज तत्यजिव तत्यजिम। लुटि धातोः अनिट्कत्वात् तासः इडागम निषेधे तथैव अत्रापि जकारस्य कुत्वेन गकारे गकारस्य चर्त्वेन ककारे। त्यक्ता त्यक्तारौ त्यक्तारः, त्यक्तासि त्यक्तास्थः त्यक्तास्थ, त्यक्तास्मि त्यक्तास्व त्यक्तास्म। दृटि स्यस्य इडागम निषेधे त्यज स्य ति, जकारस्य कुत्वं गकारः गकारस्य चर्त्वं ककारः, ककारात् परस्य स्य प्रत्ययावयव सकारस्य मूर्धन्यादेशः आदेश प्रत्यययोः। ककार मूर्धन्य शकारयोर्योगे क्षकार रूपं, तेन रूपाणि भवन्ति त्यक्ष्यति त्यक्ष्यतः त्यक्ष्यन्ति।
त्यक्ष्यसि त्यक्ष्यथ त्यक्ष्यथ त्यक्ष्यामि त्यक्ष्याव त्यक्ष्यामः। विधिलिंग पर्यंतम रूपाणि उक्तानि एव। आशीर्लिंगी त्यज्यात् त्यज्यास्ताम त्यज्यासु त्यज्याः त्यज्यास्तम त्यज्यास्त त्यज्यासम त्यज्यास्व त्यज्यास्म। लुङि हलंत लक्षण वृद्धिर्भवति। त्यज इति उपधाकारस्य आकारः। अत्याज स इ त अत्याज सीत। अत्रापि जकारस्य कुत्वं गकारः गकारस्य चर्त्वं ककारः ककारात् परस्य सिचः सकारस्य मूर्धन्यादेशः कष वर्णयोर्योगे क्षकारः। रूपं जातम् अत्याक्षीत्। द्विवचने तामी परे सिचः सकारस्य लोपो भविष्यति। सकार लोपे किम रूपं भवति? अत्याक्षीत्। अग्रे वदन्तु। अत्याक्षीत् अग्रे अत्याक्ताम्। अत्याज सताम सकारस्य झलोझलि इति लोपे जकारस्य कुत्वे गकारस्य चर्त्वे ककारे। अत्याक्षीत् अत्याक्ताम् अत्याक्षुः अत्याक्षीः अत्याक्तम् अत्याक्त अत्याक्षम् अत्याक्ष्व अत्याक्ष्म। एवं लिंगी अत्यक्ष्यत् अत्यक्ष्यताम् अत्यक्ष्यन् अत्यक्ष्यः अत्यक्ष्यतम् अत्यक्ष्यत अत्यक्ष्यम् अत्यक्ष्याव अत्यक्ष्याम। त्यक्ता इति रूपं लुटि लकारे उक्तम् अत्याक्षित इति लुङि लकारे। उभयत्रापि अनिष्कत्वं दर्शयितुम् अद्वितीये हलन्त लक्षणां वृद्धिं प्रदर्शयितुम्। अग्रे अस्ति षञ्ज संगे शोपदेशः धातुः धात्वादेशः शासः मूर्धन्य शकारस्य दन्त्यादेशः संज इति धातुर्भवति। अस्य संज धातोः सार्वधातुक लकारेषु रूपाणि शपि शपि शिति प्रत्यये परे धातोः उपधायाः नकारस्य लोपो भवति। लोपार्थं सूत्रमस्ति किम्? दंश दंश संज स्वंजाम शपि। स्वंज धातोः रूपाणि पूर्वमेव निदर्शितानि। अत्र संज धातोः रूपाणि उच्यन्ते। सार्वधातुकेषु लकारेषु शपि परतः उपधा नकारस्य लोपो भवति। नकार लोपे कृते सज अति सम्मेलने सजति। लटि सजति सजतः सजन्ति सजसि सजथः सजथ सजामि सजावः सजामः। एवमेव लोटि सजतु सजतात् सजतां सजन्तु सज सजतात् सजतं सजत सजानि सजाव सजाम। अग्रे लङि असजत असजताम असजन असजः असजतम असजत असजम असजाव असजाम। विधिलिंगी सजेत सजेताम सजेयुः सजेः सजेतम सजेत सजेयम सजेव ससेम। आर्धातुकेषु लकारेषु लिटि ससंज ससंजतुः ससंजुः ससंजिथ ससंक्थ ससंजथुः ससंज ससंज ससंजीव ससंजिम। लुटि संक्ता संक्तारौ संक्तारः संक्तासि संक्तास्ता संक्तास्थ संक्तास्मि संक्तास्व संक्तास्मः। लिटि संक्ष्यति संक्ष्यतः संक्ष्यन्ति संक्ष्यसि संक्ष्यतः संक्ष्यत संक्ष्यामि संक्ष्यावः संक्ष्यामः। आशीर्लिंगी नकार लोपे अनुजितां हलोपधायाः किङिति इति नकार लोपे सज्जात् सज्जास्तां सज्जासु सज्जाः सज्जास्तं सज्जास्त सज्जासं सज्जास्व सज्जास्म। लुङि
असांक्षित अशांक्ताम अशांक्षुः असांक्षीः अशांक्तम अशांक्त असांक्षम अशांक्ष्व अशांक्ष्म लृङि असंख्यत असंख्यताम असंख्यन असंख्यः असंख्यतम असंख्यत असंख्यम असंख्याव असंख्याम एवं संज धातोः रूपाणि अपि संपूर्णानि अत्रैव पाठविरामः। ओम शांति शांति शांति।